सरस्वती नृत्यतु वाच्य में सदा सर्वेभ्यः छात्रेभ्यः स्वागतं शुभस्वागतम्। अष्टमकक्षायाः रुचिरा पाठ्यपुस्तके आर्यभटः इति पाठं पठन्तः स्मः। अद्य अस्य पाठस्य अभ्यासं सम्पादयामः। तत्पूर्वं पाठं पठामः। पूर्वदिशायाम् उदेति सूर्यः पश्चिमदिशायाञ्च अस्तं गच्छति इति दृश्यते हि लोके। परं न अनेन अवबोध्यमस्ति यत् सूर्यो गतिशील इति। सूर्यो अचलः, पृथिवी च चला, या स्वकीये अक्षे घूर्णति इति साम्प्रतं सुस्थापितः सिद्धान्तः। सिद्धान्तोऽयं प्राथम्येन येन प्रवर्तितः स आसीत् महान् गणितज्ञः ज्योतिर्विच्च आर्यभटः। पृथिवी स्थिरा वर्तते इति परम्परया प्रचलिता रूढिः तेन प्रत्यादिष्टा। तेन उदाहृतं यत् गतिशीलायां नौकायाम् उपविष्टः मानवः नौकां स्थिराम् अनुभवति, अन्यान् च पदार्थान् गतिशीलान् अवगच्छति। एवमेव गतिशीलायां पृथिव्याम् अवस्थितः मानवः पृथिवीं स्थिराम् अनुभवति, सूर्यादिग्रहान् च गतिशीलान् वेत्ति। षट्सप्तत्यधिकचतुश्शततमे ख्रीष्टाब्दे आर्यभटः जन्म लब्धवान् इति तेनैव विरचिते आर्यभटीयम् इत्यस्मिन् ग्रन्थे उल्लिखितम्। ग्रन्थोऽयं तेन 23तमे वयसि विरचितः। ऐतिहासिकस्रोतोभिः ज्ञायते यत् पाटलिपुत्रं निकषा आर्यभटस्य वेदशाला आसीत्। अनेन इदम् अनुमीयते यत् तस्य कर्मभूमिः पाटलिपुत्रमेव आसीत्। आर्यभटस्य योगदानं गणितज्योतिषा सम्बद्धं वर्तते, यत्र संख्यानाम् आकलनं महत्त्वम् आददाति। आर्यभटः फलितज्योतिषशास्त्रे न विश्वसिति स्म। गणितीयपद्धत्या कृतम् आकलनम् आधृत्य एव तेन प्रतिपादितं यत् ग्रहणे राहुकेतुनामकौ दानवौ नास्ति कारणं। तत्र तु सूर्यचन्द्रपृथिवी इति त्रीणि एव कारणानि। सूर्यं परितः भ्रमन्त्याः पृथिव्याः चन्द्रस्य परिक्रमापथेन संयोगात् ग्रहणं भवति। यदा पृथिव्याः छायापातेन चन्द्रस्य प्रकाशः अवरुध्यते तदा चन्द्रग्रहणं भवति। तथैव पृथिवी सूर्ययोः मध्ये समागतस्य चन्द्रस्य छायापातेन सूर्यग्रहणं दृश्यते। समाजे नूतनानां विचाराणां स्वीकरणे प्रायः सामान्यजनाः काठिन्यम् अनुभवन्ति। भारतीयज्योतिषशास्त्रे तथैव आर्यभटस्यापि विरोधः अभवत्। तस्य सिद्धान्ताः उपेक्षिताः। सः पण्डितम् अन्यानाम् उपहासपात्रं जातः। पुनरपि तस्य दृष्टिः कालातिगामिनी दृष्टा। आधुनिकैः वैज्ञानिकैः तस्य च सिद्धान्ते समादरः प्रकटितः। अस्मादेव कारणात् अस्माकं प्रथमोपग्रहस्य नाम आर्यभट इति कृतम्। वस्तुतः भारतीयायाः गणितपरम्परायाः अथ च विज्ञानपरम्परायाः असौ एकः शिखरपुरुषः आसीत्। इदानीम् अभ्यासं पठामः। एकपदेन उत्तरत। प्लीज आंसर वन वर्ड। सूर्यः कस्यां दिशायाम् उदेति? सूर्यः कस्यां दिशायाम् उदेति? उत्तरं पूर्वदिशायाम्। पूर्वदिशायाम्। द्वितीयः प्रश्नः। आर्यभटस्य वेधशाला कुत्र आसीत्? आर्यभटस्य वेधशाला कुत्र आसीत्?
उत्तरं पाटलिपुत्रे। उत्तरं पाटलिपुत्रे। महान् गणितज्ञः ज्योतिर्विच्चा कः अस्ति? महान् गणितज्ञः ज्योतिर्विच्चा कः अस्ति? उत्तरम् आर्यभटः। आर्यभटः। चतुर्थप्रश्नः, आर्यभटेन कः ग्रन्थः रचितः? आर्यभटेन कः ग्रन्थः रचितः? उत्तरम् आर्यभटीयम्। आर्यभटीयम्। अन्तिमः प्रश्नः, अस्माकं प्रथमोपग्रहस्य नाम किम् अस्ति? अस्माकं प्रथमोपग्रहस्य नाम किम् अस्ति? उत्तरम् आर्यभटः। आर्यभटः। द्वितीयम् अभ्यासं पठामः। पूर्णवाक्येन उत्तरतः। पूर्णवाक्येन उत्तरतः। कः सुस्थापितः सिद्धान्तः? कः सुस्थापितः सिद्धान्तः? अत्र पश्यामः। कः सुस्थापितः सिद्धान्तः? अत्र पश्यन्तु। सूर्यः अचलः, पृथिवी च चला, या स्वकीये अक्षे घूर्णति इति साम्प्रतं सुस्थापितः सिद्धान्तः। पुनः पठामि। सूर्यो अचलः, पृथिवी च चला, या स्वकीये अक्षे घूर्णति इति सुस्थापितः सिद्धान्तः। इति सुस्थापितः सिद्धान्तः। द्वितीयं प्रश्नं पश्यामः। चन्द्रग्रहणं कथं भवति? चन्द्रग्रहणं कथं भवति? पश्यामः। चन्द्रग्रहणं कथं भवति? पश्यन्तु। पृथिव्याः छायापातेन चन्द्रस्य प्रकाशः अवरुध्यते, तदा चन्द्रग्रहणं भवति। पुनः पठामि। यदा पृथिव्याः छायापातेन चन्द्रस्य प्रकाशः अवरुध्यते, तदा चन्द्रग्रहणं भवति। स्पष्टं? तृतीयः प्रश्नः, सूर्यग्रहणं कथं दृश्यते? सूर्यग्रहणं कथं दृश्यते? तत्रैव वर्तते उत्तरम्। तत् पृथ्वी सूर्ययोः मध्ये, पृथ्वी सूर्ययोः मध्ये समागतस्य चन्द्रस्य छायापातेन सूर्यग्रहणं दृश्यते। पुनः पश्यन्तु। पृथ्वी सूर्ययोः मध्ये समागतस्य चन्द्रस्य छायापातेन सूर्यग्रहणं दृश्यते। स्पष्टम्? अनन्तरं प्रश्नः, आर्यभटस्य विरोधः किमर्थम् अभवत्? आर्यभटस्य विरोधः किमर्थम् अभवत्? समाजे नूतनानां विचाराणां स्वीकरणे प्रायः सामान्यजनाः काठिन्यम् अनुभवन्ति, अतः आर्यभटस्य विरोधः अभवत्। पश्यन्तु, एवं लिखन्तु। समाजे नूतनानां विचाराणां स्वीकरणे प्रायः सामान्यजनाः काठिन्यम् अनुभवन्ति, अतः, you should add, अतः आर्यभटस्य विरोधः अभवत्। आर्यभटस्य विरोधः अभवत्। प्रथमोपग्रहस्य नाम आर्यभटः इति कथं कृतम्? प्रथमोपग्रहस्य नाम आर्यभटः इति कथं कृतम्? पश्यन्तु। आधुनिकवैज्ञानिकैः आर्यभटे, तस्मिन् इति अस्ति खलु, तत्र आर्यभटे
तस्य च सिद्धान्ते समादरः प्रकटितः। अतः प्रथमोपग्रहस्य नाम आर्यभटः इति कृतम्। पुनः पठामि, शृण्वन्तु। आधुनिकैः वैज्ञानिकैः आर्यभटे तस्य च सिद्धान्ते समादरः प्रकटितः। अतः प्रथमोपग्रहस्य नाम आर्यभट इति कृतम्। अवगतम्? प्रथमोपग्रहस्य नाम आर्यभटः इति कथं कृतम् इति अस्माभिः ज्ञातम्। पञ्चानामपि प्रश्नानाम् उत्तराणि सम्यक् सम्पादितानि। इदानीं तृतीय अभ्यासं पश्यामः। रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुताम्। रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कुरुताम्। सूर्यः पश्चिमायां दिशायाम् अस्तं गच्छति। पश्चिमायां दिशायाम्, अत्र सप्तमी विभक्ति एकवचनम्। अत्र पश्यन्तु, दिशायाम् इत्यस्य विशेषणं पश्चिमायां। प्रश्नः भवति, सूर्यः कस्यां दिशायाम् अस्तं गच्छति? सूर्यः कस्यां दिशायाम् अस्तं गच्छति? द्वितीयं वाक्यं, पृथिवी स्थिरा वर्तते इति परम्परया प्रचलिता रूढिः। परम्परया लतया तृतीया विभक्ति, स्त्रीलिंगे तृतीया विभक्ति एकवचनम्। प्रश्ननिर्माणम् एवं कुर्मः। पृथिवी स्थिरा वर्तते इति कया प्रचलिता रूढिः? परम्परया कया प्रचलिता रूढिः? तृतीयवाक्यं, आर्यभटस्य योगदानं गणितज्योतिषसम्बद्धं वर्तते। गणितज्योतिष इत्येव दत्तं, गणितज्योतिषसम्बद्धम् इति अस्ति। अत्र वस्तुतः गणितज्योतिषेन सम्बद्धं वर्तते इति भवेत्। अतः आर्यभटस्य योगदानं केन सम्बद्धं वर्तते? सम्बन्धः अस्ति चेत् तत्र तृतीया विभक्तिः अस्ति। केन सम्बन्धः इत्यर्थे केन सम्बद्धं वर्तते। चतुर्थं वाक्यं, समाजे नूतनविचाराणां स्वीकरणे प्रायः सामान्यजनाः काठिन्यम् अनुभवन्ति। अतीव सुलभमस्ति। रामः रामौ रामाः, जनः जनौ जनाः। तस्मात् प्रश्ननिर्माणम् एवं क्रियते। समाजे नूतनविचाराणां स्वीकरणे प्रायः के काठिन्यम् अनुभवन्ति। अन्तिमवाक्यं, पृथ्वी सूर्ययोः मध्ये समागतस्य छाया मध्ये चन्द्रस्य छायापातेन सूर्यग्रहणं भवति। क्षम्यतां, पुनरेकवारं पठामि। पृथ्वी सूर्ययोः मध्ये चन्द्रस्य छायापातेन सूर्यग्रहणं भवति। रामस्य रामयोः षष्ठी विभक्ति द्विवचनम्। अतः कस्य कयोः? प्रश्ननिर्माणम् एवं कुर्मः। कयोः मध्ये चन्द्रस्य छायापातेन सूर्यग्रहणं भवति। एवं पुनरेकवारं वदामि। पश्चिमायां कस्यां, परम्परया कया, गणितज्योतिष केन सम्बद्धं, सामान्यजनाः के, पृथ्वी सूर्ययोः कयोः इति सिद्ध्यति। अद्य अस्माभिः अभ्यासत्रयं सम्पादितम्। एकपदेन उत्तरता, पूर्णवाक्येन उत्तरता एवं
प्रश्ननिर्माणं कुरुतः। अनन्तराभ्यासम् अनन्तरकक्षायां करिष्यामः। भवतु शुभदिनं, भवतु अनुदिनं, गृहे एव तिष्ठन्तु, स्वस्थाः जीवन्तु। धन्यवादाः।